भवावाजस्य संगथे क्षीरेण स्नपयामि ओं दधिक्रावुन्ना अकारुषं जिष्णोरुष्पस्य वाजिनः सुरभिनो मुखाकरत् प्रण आयुगुंसितारिषतो दधना स्नपयामि शुक्रमसिच्योतिरसि तेजोऽसि देवो वत्सवितोत्पुना त्वच्छिद्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः राज्येन स्नपयामि मधुवाता अर्तागिते मधुक्षरन्ति सिन्धवः माध्वीर्नः सन्तोषधीः मधुनक्तमुतोषसि मधुमत्पार्थिवगूरतः मधुद्योरस्तु नः पिता मधुमान्नो वनस्पतिर्मधुमागो अस्तु सूर्यः माध्वीर्गावो भवन्तु नः स्वादुष्पवस्पतिव्याय जन्मने स्वादुरिन्द्राय सुहवेतु नाम्ने स्वादुर्मित्राय वरुणाय वायवे बृहस्पतये मधुमागुम् अर्धाभ्यः अफला अपुष्पायाश्च पुष्पिणीः बृहस्पतिप्रसूतास्तानो मुञ्चन्त्वगुंहसः अघोर ऋषिः अनुष्टुप्छन्दः सङ्कर्षणमूर्तिस्वरूपो योऽसावादित्यः स एष रुद्रो देवता अग्निकृतचरमायागुंशतद्रीय विनियोगः तिस्रःपङ्कजः सत्त्वानुष्टुभेः परमेश्वर ऋषिः अग्निहोत्रात्मने अंगुष्ठाभ्यां नमः वयो भवे च दर्शपूर्णमासात्मने तर्जनीभ्यां नमः नमः शंकराय च चातुर्मास्यात्मने मध्यमाभ्यां नमः वयस्कराय च निरूढवशबन्धात्मने अनामिकाभ्यां नमः नमः शिवाय च ज्योतिष्ठोमात्मने कनिष्ठिकाभ्यां नमः शिवतराय च सर्वयज्ञकृत्वात्मने करतलकरपृष्ठाभ्यां नमः नमः शम्भवे च अग्निहोत्रात्मने हृदयाय नमः मयो भवे च दर्शपूर्णमासात्मने शिरसे स्वाहा नमः शंकराय च चातुर्मास्यात्मने शिखायै वषटु वयस्कराय च निरूढवशबन्धात्मने कवचाय हुं नमः शिवाय च ज्योतिष्ठोमात्मने नेत्रत्रजाय वौषटु शिवतराय च सर्वयज्ञकृत्वात्मने अस्त्राय भटु उद्भवस्वरोमिति दिग्बन्धः धिजानम् ब्रह्माण्डमाविस्फुरज्योतिस्फाटिकलिङ्गमौलिविलसत्पूर्णेन्दुवान्तामृतैः हस्तोकाप्लुतलोकवीशमनिशं रुद्रानुवाकाञ्जपन् ध्याये दीप्सितसिद्ध ध्रुवपदं विप्रोभिषिञ्चेच्छिवम् ब्रह्माण्डव्याप्तदेहा भुजगहिमरुचा भासमाना भुजङ्गैः कंठे कालाः कवर्धाः कलितशशिकलाश्चण्डकोदण्डहस्ताः त्रिजक्तारुद्राक्षमालाः सुललितवपुषः शाम्भवा मूर्तिभेदाः रुद्राः श्रीरुद्रसूक्तप्रकटितविभवान् अप्रयच्छन्तु सौख्यम् शञ्च मे मजश्च मे प्रियञ्च मेऽनुकामश्च मे कामश्च मे सौमनसश्च मे भद्रञ्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणञ्च मे यन्ता च मे धर्ता च मे धृतिश्च मे विश्वञ्च मे महश्च मे संविच्च मे ज्ञात्रञ्च मे सूश्च मे प्रसोश्च मे सीरञ्च मे लजश्च अर्धञ्च मे यक्ष्मञ्च मे नामयच्च मे जीवातुश्च मे दीर्घायुत्वञ्च मे नमित्रञ्च मे भयञ्च मे सुखञ्च मे शयनञ्च मे सुदिनञ्च मे द्राजा ओम नमस्ते रुद्रमन्यव उतोत इषवे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः यात इषश्चिवतमा शिवं बभूव ते धनुः शिवाशरव्या यात पतजानो रुद्रमृळया याते रुद्रशिवा तनोरघोरा पापकाशिनी तजानस्तनुभाषन्तभया गिरिशन्ताभिचाकशीः यामिषङ्गिरिषन्तहस्ते बिभर्ष्यस्तवे शिवाङ्गिरित्रताङ्कुर्माहि गोंसे पुरुषं जगतो
शिवेन वतसा त्वा गिरिशाच्छा वदामसि यथा नः सर्वमिज्जगदजक्ष्मको समना असतो अध्यवोच तदव्यक्ता प्रथमो दैव्योऽभिषको अहीकुश्च सर्वाञ्जम्भजन् सर्वाश्च जातु धान्यः असो यस्ताम्रो अरुणमुत बभ्रः सुमङ्गलः अथो य इषुधिस्तवारे अस्मन्निधेहितम् नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय रुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे सेनान्ये दिशाञ्च पतये नमो नमो वृक्षेभ्यो पशूनां पतये नमो नमः सस्पिञ्जराय त्विषीमते पथीनां पतये नमो नमो बभ्युषाय विव्याधिने नानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवत्यहे जगतां पतये नमो नमो रुद्राय तताविने क्षेत्राणां पतये नमो नमः सूताय हन्त्याय वना नमो नमो रोहिताय स्तपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वानिजाय कक्षाणां भुवन्तये वारिवस्कृताय औषधीनां पतये नमो नमः उच्चैर्घोषाय क्रन्दयते पत्तीनां पतये नमो कृत्स्नवेताय धावते सत्त्वनां पतये नमः नमः सहमानाय निव्याधिन आव्याधिनीनां पतये नमो नमः ककुभाय निषङ्गिने स्तेनानां पतये नमो नमो निषङ्गिन इषुधिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्ताजूनां पतये नमो नमो निचेवे परिचरायारण्यानां सृगाविभ्यो जिघागुंसद्भ्यो मुष्टतां पतये नमो नमो शिवद्भ्यो नक्तञ्चरद्भ्यः प्रकृन्तानां पतये नमो नमः उष्णीशिने गिरिचराय बलुञ्चानां पतये नमो नमः इषुभद्भ्यो धन्वाभ्यो नमो नमः आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमोऽस्यभ्यो वो नमो नमः आसीनेभ्यः शयानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्यो अश्वपतिभ्यश्च वो नमः नमः आव्याधिनीभ्यो विविध्यन्तेभ्यश्च वो नमो नमः उगनाभ्यस्त्रिगोहतेभ्यश्च वो नमो नमो वृक्षपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथिभ्यो भ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षत्रुभ्यः सङ्ग्रहीतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः इषकृद्भ्यो धन्वकृद्भ्यश्च वो नमो नमो मृगयभ्यश्च वो नमो नमः श्वभ्यश्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च सितिकण्ठाय च नमः कपर्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च सिपिविष्टाय च नमो केशुमते च नमो ह्रस्वाय च वामनाय च नमो बृहद्वर्षीयसे च नमो वृद्धाय च संवृध्वने च नमो अग्रजाय च प्रथमाय च नमः आशवे राज च नमः शीघ्रजाय च शीभ्याय च नमः ऊर्म्याय च वस्वन्याय च नमः स्रोतस्य दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च अपकल्पाय च नमो
बुद्धिजाय च नमः सोऽभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नम उर्वर्याय च खल्याय च नमः श्लोक्याय वसान्याय च नमो मन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आसुषे चाशुरथाय च नमः शूराय चावभिन्दते च नमो वर्मिने च वरूथिने च नमो कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय चाहनन्याय च नमो धृष्णवे च प्रवृषाय च नमो रहिताय च नमो निषङ्गिने चेषु धिमते च नमस्तीक्ष्णे च वेचायुधिने च नमस्वायुधाय च सुधन्वने च नमस्रुत्याय च काट्याय च नीप्याय च नमः सूत्याय च सरस्याय च नमो नाट्याय च वैशन्ताय च नमः कूप्याय च वट्याय च नमो वर्ष्याय च नमो मेघ्याय च विद्युद्याय च नम ईद्रियाय च दप्याय च नमो वात्याय च रेश्मियाय च नमो स्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नमः शङ्घाय च पशुपतये च नमः उग्राय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्थ्याय च कूल्याय च नमः कार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आतार्याय च याय च नमः शस्प्याय च फेन्याय च नमः सिगत्याय च प्रवाक्याय च नमः हिरण्याय च प्रपथ्याय च नमः किगोशिराय च क्षगनाय च नमः कपर्दिने च पुरस्तजे च नमो ह्याय च गृह्याय च नमस्तल्प्याय च केह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदयाय च निवेश्याय च नमः पाकुंसव्याय च रथस्याय च नमः शुष्याय च हृद्याय च नमो लभ्याय च नमः ऊर्व्याय च सूर्म्याय च नमः पर्याय च पर्णशद्याय च नमो बकुरमानाय च विघ्नते च नमः आख्यदते प्रख्यदते च नमो वह्किरिकेभ्यो देवानागो हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्वत्केभ्यो नमः आनिर्हतेभ्यो नमः आमीवत्केभ्यः द्रापे अन्धसस्पते दरिद्रन्नीलरोहिता येषां पुरुषाणामेषां पशूनां मा भेर्मा रोमो येषां किञ्चनामवतो या ते रुद्रशिवातनो शिवा विश्वाह भेषजी शिवा रुद्रस्य भेषजी तजानो मृडजीवसे इमागो रुद्राय तवसे कवर्तिने क्षगद्वीराय प्रभरामहे मतिम् यथा नश्यमसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरं मृडानो रुद्रोतनो मयस्कृधिक्षयद्वीराय नमसा विधेमते यच्छञ्चयोश्चमनुरायजेऽपि च ततस्याम तव रुद्रप्रणीतौ मानो महान्तमुत मानो अद्भकं मान उक्षन्तमुत मानभुक्षितम् मानो वधेः पितरं मोदमातरं प्रियामाणस्तनुवो रुद्ररीरिषः मानस्तोके तनये मान आयुषि मानो गोषु मानो अश्वेषुरीरिषः वीरान्मानो रुद्रभाविधो वधीर्हविष्मन्तो नमसा विधेमते आराप्ते गोघ्नमुतपूरुषघ्ने क्षयद्वीराय सुम्नमस्मेते अस्तु रक्षाजनो अधिजदेव ब्रूह्यथा जनः शर्म यच्छद्विवरुहाः स्तुहि श्रुतं गर्तसदयुवानं मृगन्न भीममुपहत्नुमुग्रम् दुराचरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निवपन्तु सेनाः रुद्रस्य हेतुर्वृणक्तु परित्वेषस्य दुर्मतिरघायोः अवस्थिरामघवद्भ्यस्तनुष्वमेढ्यस्तोकायतनजाय मृडजा मीढस्तमशिवतमशिवो नः सुमना भव परमे वृक्षायुधन्निधाय वृत्तिं वसान आचल पिनाकं बिभ्रदागहि विगिरधविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगो हेतयोऽन्यमस्मन्निवपन्तु ताः
सहस्राणि सहस्रधा बाहुभोस्तव हेतयः तासामीशानो भगवः पराचीनामुखाकृधि सहस्राणि सहस्रशो ये रुद्रा अधिभूम्याम् तेषागो सहस्रयोजने वधन्वानि तन्मसि अस्मिन्महत्यर्नवेन्तरिक्षे भवा अधि नीलग्रीवाश्रितिकण्ठाः सर्वा अधः क्षमाचराः नीलग्रीवाश्रितिकण्ठाजवगो रुद्रा उपश्रिताः ये वृक्षेषु सस्पिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिखासः कमर्दिनः ये अन्नेषु विविध्यन्ति पात्रेषु पिबतो जनानो ये पथां पथिरक्षय ऐलमृदाययुधः ये तीर्थानि प्रतरन्ति सृगावन्तो निषङ्गिनः य एतावन्तश्च भूजागुंसश्च दिशो रुद्राविदस्थिरे तेषागो सहस्रयोजने वधन्वानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्यायेऽन्तरिक्षे ये दिवे येषामन्नं वातो तेभ्यो दश प्राचेर्दश दक्षिणा दश प्रदेशेर्दशोदेशेर्दशोर्ध्वास्तेभ्यो नमस्ते नो मृडयन्तु ते यन्विष्णोजश्च न वेष्टितं वोजम्भे दधामि यम्भगय्यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् यो रुद्रो अग्नौ यो अप्सुज ओषधीषु यो रुद्रो विश्वाभुवना विवेश तस्मै रुद्राय नमो अस्तु एते सहस्रमजितं पाशा मृत्यो मर्त्याय हन्तवे तान् यज्ञस्य मायया सर्वानवयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा प्राणानां ग्रन्थिरसि रुद्रो मा विशान्तकः तेनान्नेनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि सदाशिवो अग्ना विष्णो सजोषसे मा वर्धन्तु वाङ्गिरः युम्नैर्वाजेभिरागतम् वाजश्च मे प्रसवश्च मे प्रियतिश्च मे प्रसितिश्च मे धीतिश्च मे कृतश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे सुवश्च मे प्राणश्च मे पानश्च मे ज्ञानश्च मे तुश्च मे चित्तञ्च आधीतञ्च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रञ्च मे बलञ्च मभोजश्च मे सहश्च आजुश्च मे जरा च आत्मा च मे तनुश्च मे शर्म च मे वर्म च मे प्राण च मे स्थान च मे परोगोष च मे शरीरान च मे ज्येष्ठ्यञ्च महाधिपत्यञ्च मे मन्युश्च मे भामश्च मे मश्च मे म्भश्च मे चेमा च मे महिमा च मे वरिमा च मे प्रथिमा च मे भस्मा च मे द्राघुजा च मे वृद्धञ्च मे वृद्धिश्च मे सत्यञ्च मे श्रद्धा च मे जगच्च मे धनञ्च मे वसश्च मे क्रीडा च मे मोदश्च मे जातञ्च मे जनिष्यमानञ्च मे सूक्तञ्च मे सुकृतञ्च मे वित्तञ्च मे वेद्यञ्च मे भूतञ्च मे भविष्यच्च मे सुखञ्च मे सुपथञ्च अर्धञ्च अर्धश्च मे क्लुप्तञ्च मे क्लुप्तिश्च मे मतिश्च मे सुमतिश्च मे शञ्च मे मयश्च मे प्रियञ्च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे भगश्च मे द्रविणञ्च मे जन्ता च मे धर्ता च मे क्षेमश्च मे धृतश्च मे विश्वञ्च मे महश्च मे संविच्च मे ज्ञात्रञ्च मे सूश्च मे प्रसूश्च मे शीरञ्च मे लजश्च मार्तञ्च मे लक्ष्मञ्च मे नामयञ्च मे जीवातुश्च मे दीर्घायुत्वञ्च मे नमित्रञ्च मे भयञ्च मे सुखञ्च मे सजनञ्च मे सूषा च मे सुदिनञ्च मे ऊर्ध्व मे सोनृता च मे पजश्च मे रसश्च मे मधुश्च मे सद्भिश्च मे सपेतिश्च मे प्रसिश्च मे वृष्टिश्च मे जैत्रञ्च औद्धर्यञ्च मे रजिश्च मे राजश्च मे पुष्टञ्च मे पुष्टिश्च मे विभुत मे प्रभुत मे बहुत मे भूजश्च मे पूर्णञ्च मे
उत्तरञ्च मे क्षुतश्च मे कूजवाश्च मेऽन्नञ्च मे क्षुच्च मे व्रेहजश्च मे जवाश्च मे मासाश्च मे तिलाश्च मे मुद्गाश्च मे खल्वाश्च मे गोधूमाश्च मे मधुराश्च मे प्रियङ्गवश्च मे नवश्च मे श्यामाकाश्च मे नीवाराश्च मे अस्माच मे मृत्तिकाच मे गिरगिश्च मे पर्वताश्च मे शिखताश्च मे वनस्पतयश्च मे हिरण्यञ्च मेजश्च मे प्रभश्च मे श्यामञ्च मे लोहञ्च मे अग्निश्च आपश्च मे विरुधश्च म ओषधश्च मे पच्यञ्च मे कृष्णपच्यञ्च मे ग्राम्याश्च मे पचव आरण्याश्च यज्ञेन कल्पन्तां वित्तञ्च मे भूतञ्च मे भूतिश्च मे वसुच मे वसतिश्च मे कर्म च मे शक्तिश्च मे अर्थश्च म एवश्च म इतिश्च मे गतिश्च मे अग्निश्च म इन्द्रश्च मे सोमश्च म इन्द्रश्च मे सविता च म इन्द्रश्च मे सरस्वती च म इन्द्रश्च मे पूषा च म इन्द्रश्च मे बृहस्पतिश्च म इन्द्रश्च मे मित्रश्च म इन्द्रश्च मे वरुणश्च म इन्द्रश्च मे इन्द्रश्च मे धाता च म इन्द्रश्च मे विष्णुश्च म इन्द्रश्च मे अश्विनौ च म इन्द्रश्च मे मरुतश्च म इन्द्रश्च मे देवा इन्द्रश्च मे पृथिवी च म इन्द्रश्च मे अन्तरिक्षं च म इन्द्रश्च मे द्यौश्च म इन्द्रश्च मे दिशश्च म मूर्धा च म इन्द्रश्च मे प्रजापतिश्च म इन्द्रश्च मे अगुंसश्च मे रश्मिश्च मे गाभ्यश्च मे धिपतिश्च मम वागुंसश्च मेऽन्तर्यामश्च म इन्द्रवायवश्च मे वरुणश्च म आश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्धी च म आग्रयणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च म ऋतुग्रहाश्च मे दिग्राह्याश्च म इन्द्राग्निश्च मे वैश्वदेवश्च मे मरुत्पतीयाश्च मे माहेन्द्रश्च महादित्यश्च मे सावित्रश्च मे सरस्वतश्च मे पौष्णश्च मे पात्रीमतश्च मे हारियोजनश्च मे युद्धश्च मे बर्हिश्च मे वेदिश्च मे धिष्णिजाश्च मे धृतश्च मे चमसाश्च मे स्वरवश्च मपुपरवाश्च मे धिषवनेश मे द्रोणकरसश्च मे वायुव्यानि च मे पूतभृश्च महाधवनीयश्च महाग्निघ्रञ्च मे हविर्धानञ्च मे गृहाश्च मे सदश्च मे मे पचताश्च मे वभृतश्च मे स्वगाकारश्च मे अग्निश्च मे धर्मश्च मे अर्कश्च मे सूर्यश्च मे प्राणश्च मे श्वमेधश्च मे पृथिवी च मे दितिश्च मे द्यौश्च मे शक्वरीरङ्गुलज्योतिषश्च मे यज्ञेन कल्पन्तामृश्च मे साम च मे यजुश्च मे दीक्षा च मे तपश्च म ऋतुश्च मे व्रतञ्च मे होरात्रयोः दृष्ट्या बृहद्रथन्तरे च मे यज्ञेन कल्पेताम् गर्भाश्च मे वत्साश्च मे त्रिजविश्च मे त्रिजवी च मे दित्यवाच्च मे दित्योहि च मे पञ्चावी च मे त्रिवत्सश्च मे त्रिवत्सा च मे तुर्यवाच्च मे तुर्योहि पष्ठवाच्च मे पष्ठोहि च मवृक्षा च मे वशा च मर्षभश्च मे वेहश्च मे नड्वाञ्च मे धेनुश्च म आयुर्यज्ञेन कल्पतां प्राणो यज्ञेन कल्पतामपानो यज्ञेन कल्पतां ज्ञानो यज्ञेन कल्पतां चक्षुर्यज्ञेन कल्पतां यज्ञेन कल्पतां मनो यज्ञेन कल्पतां वाग्यज्ञेन कल्पताम् आत्मा यज्ञेन कल्पतां यज्ञो यज्ञेन कल्पताम् एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे नवदश त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश तम एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च सप्तविंशतिश्च मे नवविंशतिश्च म एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे षौ च मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशच्च मे षट्त्रिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे अष्टाचत्वारिंशच्च मे द्वादश्च प्रथमश्च कृतश्च शुभश्च मूर्धानं यश्चान्त्याजनश्चान्त्यश्च भुवनश्च भुवनश्चाधिपतिश्च इडा देवहोर्मनुर्यज्ञनेर्बृहस्पतिरुत्थामदानि सगोषद्विश्वे देवास्तु
मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतीं देवेभ्यो वाचमुद्यासको शुश्रूषेभ्यः मनुष्येभ्यस्तम्मा देवा अवन्तु शोभायै पितरो नु वदन्तु। ॐ शान्ति शान्ति शान्तिः। शीरुषा पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो वृत्वा अत्यतिष्ठद्दशाङ्गुलम् पुरुष एवेदनु सर्वम् यद्भूतं यच्च भव्यम् उतामृतत्वस्येषानः यदन्नेनापि रोहति एतावानस्य महिमा अतोऽध्यायागुश्च पूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्धबुधैः पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वं व्यक्रामतो साशनानशने अभि तस्माद्विराडजायत विराजो अधिपूरुषः स जातो अध्यज्यत पश्चात् भूमिमथो पुरः यत्पुरुषेण हविषा देवायज्ञमतन्वत वसन्तो अस्यासीदाज्यम् ग्रीष्म युद्धः शरद्धरिः सप्तास्यासन् परिषयः त्रिसप्तसविधः कृताः देवायज्ञं तन्वानाः अबध्नन् पुरुषं पशुं तैयज्ञं परेति प्रोक्षन्नो पुरुषं जातमग्रतः तेन देवा अजजन्त साध्याक्षयश्च ये तस्माद्यज्ञात् सर्वहुतः संभृतं वृषदाज्यं पशोगस्तागश्चक्रे वायव्यानो आरण्यान् ग्राम्याश्च ये तस्माद्यज्ञात् सर्वहुतः अर्थः सामान्यजज्ञिरे छन्दानोऽसि जज्ञिरे तस्मादो यजस्तस्मादजायत तस्मादश्वा अजायन्त एके चोभयादतः गावो हजज्ञिरे तस्मादो तस्माज्जाता अजावयः यत्पुरुषं यकथुः कलिहां व्यकल्पयन् मुखङ्गिमस्य कौ बाहु कामोरोपादावुच्येते ब्राह्मणोऽस्य मुखमासीत् बाहोराजन्यः कृतः ऊरोदनस्य यद्वैश्यः पद्भ्यागो शूद्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षम् शीर्ष्णोद्यौ समवर्तत भूमिर्दिशश्रोत्रादु तथा लोकान् अकल्पयन् वेदाहमेकं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदनु यदास्ते धाता पुरस्ताद्यमुदाजहार शक्रः प्रविद्वान् प्रतिशतस्रः तमेवं विद्वानमृतयः भवति नान्यः पन्थाः अजनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् एहनाकं महिमानः सदन्ते यत्र पूर्वे साध्याः सन्ति देवाः अभ्युसम्भूतगणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् रुद्रोऽसि वरुणोऽसि समहं विश्वे देवैः क्षत्रस्य नाभिरसि क्षत्रस्य योनिरसि स्वनामासीद सुषदामासीद मात्वाहि गुंसीत् मामाहि गुंसीत् निशसादधृतव्रतो वरुणः पश्यास्वा
साम्राज्याय सुक्रतुः देवस्य त्वा सवितुः प्रसवे अश्विनोर्बाहुभ्याम् पूष्णो हस्ताभ्याम् अश्विनोर्भैषज्येन तेजसे ब्रह्मवर्चसायाभिषिञ्चामि देवस्य त्वा सवितुः प्रसवे अश्विनोर्बाहुभ्याम् पूष्णो हस्ताभ्याम् सरस्वत्यै भैषज्येन वीर्यायान्नाद्यायाभिषिञ्चामि देवस्य त्वा सवितुः प्रसवे अश्विनोर्बाहुभ्याम् पूष्णो हस्ताभ्याम् इन्द्रस्येन्द्रियेण श्रियै यशसे बलायाभिषिञ्चामि अर्यमनं बृहस्पतिमिन्द्रं दानाय चोदयात् वाचं विष्णुगो सरस्वतीगो सवितारं च वाजिनं सोमगो राजानं वरुणमग्निमन्वारभामहे आदित्यान् विष्णुगो सूर्यं ब्रह्माणं च बृहस्पतिम् देवस्य त्वा सवितुः प्रसवेऽश्विनोर्बाहुभ्याम् पूष्णो हस्ताभ्यां सरस्वत्यै वाचो यन्तुर्यन्त्रेणाग्ने त्वा साम्राज्येनाभिषिञ्चामीन्द्रस्य बृहस्पते स्वा साम्राज्येनाभिषिञ्चामि वसवस्त्वा पुरस्तादभिषिञ्चन्तु जागत्वेन छन्दसा रुद्रास्त्वा दक्षिणतोऽभिषिञ्चन्तु त्रैष्टुभेन छन्दसा आदित्यास्त्वा पश्चादभिषिञ्चन्तु जागतेन छन्दसा बृहस्पतिस्वोपरिष्टादभिषिञ्चतु पाङ्क्तेन छन्दसा रुद्राय स्थिरधन्वने गिरः क्षिप्रेषवे देवाय स्वधाम्ने अषाढाय सहमानाय मीढुषे तिग्मायुधाय भरता शृणोतना स्वादत्तेभिरुद्रशन्तमेभिः शतगोहिमा अशीयभेषजेभिः यस्मद्देशो वितरं व्यगोहः व्यमीवागुश्चातयस्वाविशोचीः अर्हन् बिभर्षिमानस्तोके आते पितर्मरुतागो सुम्नमेतो मानः सूर्यस्य सन्दृशो युयोधाः अभिनो वीरो अर्वदिक्षमेता प्रजायै महिरुद्रप्रजाभिः एवा बभ्रो वृषभचेकिताना यथा देवनहृणीशेन हगुंसि आवनः शूर्णो रुद्रेह बोधि बृहद्वदेम विदधे सुवीराः परिणो रुद्रस्य हेदेस्तु हि श्रुतम् मीढुष्टमारुहन् बिभर्षि त्वमग्ने रुद्र आवो राजानम् तमुष्टु हि यस्त्विषुः सुधन्वायो विश्वस्य क्षगतिभेषदस्य यक्ष्वामहे मनसाय रुद्रन्नमोभिर्देवमसुरन्तु स्वा अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभेषजोऽयं शिवाभिमर्शनः ये ते सहस्रमयुतं पाशा मृत्यो मर्त्याय हन्तवे तानु यज्ञस्य मायया सर्वानवयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा प्राणानां ग्रन्थिरसि रुद्रो मा विशान्तकः तेनान्नेनाभ्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि सह नौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः धन्याभिषेकोऽस्तु कनकाभिषेकोऽस्तु सुवर्णाभिषेकोऽस्तु
పంచామృతాభిషేకో అస్తు బ్రాహ్మణసహాయేన యథాశక్తి మహాన్యాసపూర్వక యథాశక్తి ఏకాదశ రుద్ర శాంతివారాభిషేకో అస్తు. నమః పార్వతీపతయే హర హర మహాదేవ హర. ఏడుకొండలవాడ వెంకటరమణ గోవింద గోవింద. శ్రీ గంగా భ్రమరాంబికా సమేత మల్లికార్జున స్వామికి జై. వామదేవాయ నమః. స్నానం సమర్పయామి. కైలాసయంత్రప్రస్థానేన మహాలింగ పరమశివదేవతాభ్యో నమః. హిరణ్యాభిషేకోస్తు సువర్ణాభిషేకోస్తు నానావిధఫలాభిషేకోస్తు. ఓం హ్రీం నమః శివాయ. జ్యేష్ఠాయ నమః. వస్త్రయజ్ఞం సమర్పయామి. ఉపవేదం సమర్పయామి. ఓం హ్రీం నమః శివాయ. శ్రేష్ఠాయ నమః. ఆభరణం సమర్పయామి. ఓం హ్రీం నమః శివాయ. కాలాయ నమః. దివ్యశ్రీ చందనం సమర్పయామి. ఓం హ్రీం నమః శివాయ. కలవిగ్రహణాయ నమః. శ్వేతాక్షతాన్ సమర్పయామి. ఓం హ్రీం నమః శివాయ. బలవిగ్రహణాయ నమః. బిల్వదలైః పూజయామి. త్రిదలం త్రిగుణాకారం త్రినేత్రం చ త్రియాయుధం త్రిజన్మ పాప సంహారం ఏకబిల్వం సమర్పణం. కాశీక్షేత్ర నివాసం చ కాలభైరవ దర్శనం. ప్రయాగే మాధవం దృష్ట్వా ఏకబిల్వం సమర్పణం. దర్శనం బిల్వవృక్షశ్చ స్పర్శనం పాపనాశనం. అఘోర పాప సంహారం ఏకబిల్వం సమర్పణో. ఓం నిధనవతయే నమః సోమాయ నమః. ఓం నమస్తామ్రాజ నమః. ఓం అరుణాజ నమః. ఓం నమః శంగాజ నమః. ఓం పశుపతయే నమః. ఓం నమః వక్రాజ నమః. ఓం భీమాజ నమః. ఓం నమో గ్రేవధాజ నమః. ఓం దూరేవధాజ నమః. ఓం నమో హంత్రే చ నమః. ఓం హనీయసే చ నమః. ఓం నమో వృక్షేభ్యో నమః. ఓం హరికేశేభ్యో నమః. ఓం నమస్తారాయ నమః. ఓం నమః శంభవే చ నమః. ఓం మయోభవే చ నమః. ఓం నమః శంకరాయ చ నమః. ఓం మయస్కరాయ చ నమః. ఓం నమః శివాయ చ నమః. ఓం శివతరాయ చ నమః. ఓం నమః సోమాయ సోమాయ చ రుద్రాయ రుద్రాయ చ నమః. నమస్తామ్రాయ తామ్రాయ చ అరుణాయ అరుణాయ చ నమః. నమః శంగాయ శంగాయ చ పశుపతయే పశుపతయే చ పశుపతయ ఇతి పశుపతయే చ నమః. నమ వక్రాయ వక్రాయ చ భీమాయ భీమాయ చ నమః. నమో అగ్రేవధాయ అగ్రేవధాయ చ అగ్రేవధాయేత్యగ్రే వధాయ చ దూరేవధాయ దూరేవధాయ చ దూరేవధాయేతి దూరేవధాయ చ నమః. నమో హంత్రే హంత్రే చ హనీయసే హనీయసే చ నమః. నమో వృక్షేభ్యః వృక్షేభ్యో హరికేశేభ్యః హరికేశేభ్యో నమః. హరికేశేభ్య ఇతి హరికేశేభ్యః. నమస్తారాయ తారాయ నమః. నమః శంభవే శంభవే చ శంభవ ఇతి శంభవే చ మయోభవే మయోభవే చ మయోభవ ఇతి మయః భవే చ నమః. నమః శంకరాయ శంకరాయ చ శంకరాయేతి శంకరాయ చ మయస్కరాయ మయస్కరాయ చ మయస్కరాయేతి మయః
कराय च नमः नमः शिवाय शिवाय च शिवतराय शिवतराय च शिवतराजेति शिवतराय च नमः नमस्तीक्ष्याय तीक्ष्याय च कूल्याय कूल्याय च नमः नमः पाद्याय पाद्याय च वाद्याय अवाद्याय च नमः नमः प्रतरणाय प्रतरणाय च प्रतरणायेति प्रतरणाय चोत्तरणाय उत्तरणाय च उत्तरणायेत्युतोत्तरणाय च नमः नमः आचार्याय आचार्याय च आचार्यायेत्य आचार्याय चालाद्याय आलाद्याय च आलाद्यायेत्य आलाद्याय च नमः नमः शिष्याय शिष्याय च फेन्याय फेन्याय च नमः नमः सिकत्याय सिकत्याय च प्रवाक्याय प्रवाक्याय च प्रवाक्यायेति प्रवाक्याय चेति च कैलासयन्त्रप्रस्तारेण महालिंग परमशिव देवताभ्यो नमः नानाविध परिमल पत्र पुष्पानि पूजयामि ओम ह्रीं नमः शिवाय बलाय नमः धूपमाघ्रापयामि ओम ह्रीं नमः शिवाय बलप्रमथनाय नमः दीपं दर्शयामि सूर्यो ज्योतिः ओम ह्रीं नमः शिवाय सर्वभूतदमनाय नमः ओम भूर्भुवस्सुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् सत्यं वर्तेन परिषिञ्जामि कैलासयन्त्रप्रस्तारेण महालिंग परमशिव देवताभ्यो नमः अवसरार्थं नारिकेलनैवेद्यं समर्पयामि अमृतमस्तु अमृतोपस्तरणमसि ओम प्राणाय स्वाहा ओम अपानाय स्वाहा ओम व्यानाय स्वाहा ओम उदानाय स्वाहा ओम समानाय स्वाहा ओम ब्रह्मणे स्वाहा मध्ये मध्ये पानीयं समर्पयामि अमृताभिधानमसि उत्तराभोजं समर्पयामि हस्तो प्रक्षालयामि पादो प्रक्षालयामि पुनरात्मनि समर्पयामि ओम ह्रीं नमः शिवाय मनोन्मनाय नमः ताम्बूलं समर्पयामि नीराजनम् ओम अघोरेभ्यो घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते सुभद्ररूपेभ्यः सम्राजन्यभराज्ञाभिश्रेभ्याचनाग्रहे कस्मे राष्ट्रस्ययां केतयामादकं सृजामहे सन्ततश्रीरस्तु समस्तमङ्गलानि भवन्तु नित्यश्रीरस्तु नित्यमङ्गलानि भवन्तु महाकैलासयन्त्रप्रस्तारेण महालिंग परमशिव देवताभ्यो नमः आनन्दकर्पूरनीराजनं दर्शयामि नीराजनानन्तरं पुष्पार्घ्यं समर्पयामि नमस्करोमि हर नमः पार्वतीपतये हर हर महादेव हर ब्रह्मराम्बा समेत मल्लिकार्जुन स्वामी वारिकी जय ओम तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् राजाधिराजाय प्रथय्य साहिते नमो वयं वै श्रवणाय ब्रह्महे स मे कामान् कामकामाय मह्यं कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः ॐ तद्ब्रह्मा ॐ तद्वायुः
ఓం తదాత్మా ఓం తత్సత్యం ఓం తత్సర్వం ఓం తత్పురోర్నమః అంతశ్చరతి భూతేషు గుహాయాం విశ్వమూర్తిషు తం యజ్ఞస్త్వం వసుస్తానస్త్వమింద్రస్త్వం తత్రస్త్వం విష్ణస్త్వం బ్రహ్మత్వం ప్రజాపతిః త్వద్దదాప ఆపో జ్యోతిరసోవ్రతం బ్రహ్మ భూర్భువస్సువరోం ఈశానः సర్వవిద్యానామీశ్వరः సర్వభూతానాం బ్రహ్మాధిపతిర్బ్రహ్మణోధిపతిర్బ్రహ్మ శివో మే అస్తు సదా శివో కైలాసయంత్రప్రస్థారేణ మహాలింగ పరమశివదేవతాభ్యో నమః పాదారవిందయోః పుష్పాంజలి సమర్పయామి సువర్ణవేదోక్తమంత్రపుష్పం సమర్పయామి ఆత్మప్రదక్షిణ నమస్కారాన్ని సమర్పయామి వరసా సరసా దృష్ట్యా మనసా వచసా తథా పద్యాంగరాభ్యాం కర్ణాభ్యాం ప్రణామోష్టాంగ ఉచ్యతే మనసా ఆత్మ ప్రదక్షిణ సాష్టాంగ నమస్కారాన్ని సమర్పయామి క్షత్రం సమర్పయామి చామ్రేణ వీజయామి నృత్యం దర్శయామి గీతం శ్రావయామి సమస్త రాజోపచార సత్యోపచార భక్తోపచార పూజాన్ సమర్పయామి మంత్రహీనం క్రియాహీనం భక్తిహీనం మహేశ్వర యత్పూజితం మయా దేవా పరిపూర్ణం తదస్తదే అనేన మయా కృతేన అన్యోన్య సహాయేన మహారుద్ర సహిత చతుసంధ్యాగాక్షే కర్మణి పంచమ దివస అంతేనా 5వ రోజు కదా పంచమ దివస ప్రాతకాల మహన్యాసపూర్వక నమక ప్రశ్నచమకానువాక సత్యోజాత విధానేన యావచ్చక్తి జైన ధ్యానావాహనాది షోడశోపచార పూజా చ భగవాన్ సర్వాత్మకః కైలాసయంత్ర ప్రస్తారేణ మహాలింగ పరమశివదేవతార్పణమస్తు ఓం అపరాధ చెప్పండి అంత కూడా అపరాధ సహస్రాణి క్రియంతే అహర్నిశం మయా దాసోహం ఇతి మాం మత్వా క్షమస్వ పరమేశ్వర ఆయుర్దేహి యశోదేహి శ్రియం సౌఖ్యం చ దేహి మే పుత్రాన్ పౌత్రాన్ ప్రపౌత్రాంశ్చ దేహి మే పరమేశ్వర కైలాసయంత్ర ప్రస్థారేణ మహాలింగ పరమశివదేవతాభ్యో నమః సర్వ అపరాధ నమస్కారాన్ సమర్పయామి ఆభ్యర్చేర్భరతో నమో నమాభ్యాజ హరివో వర్ధమానః యదా స్తోతృభ్యో మహిగోత్రానుజాసి భూజిష్ఠమాజతదేశ్యామ బ్రహ్మ ప్రావాదిస్మతన్నో మాహాసీదు ఓం శాంతి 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 ఏతత్ఫలం పరమేశ్వరార్పణమస్తు ఆత్మ్యా కేశవాజ స్వాహ ఓం నారాయణాయ స్వాహ మాధవాయ స్వాహ కేశవాజ నమః నారాయణాయ నమః ఆయన కూడా ఇవ్వండి గోవింద విష్ణుమధునాథ విక్రమ వామనాథరేంద్ర ఋషికేశపద్మనాభాద మధుర సంకర్షణ వాసుదేవ ప్రజానాథ జనాద్రౌపేంద్ర హరే కృష్ణాయ నమః శ్రీకృష్ణ పరబ్రహ్మణే నమో నమః 11 సార్లు ఓం నమ శివాయ ఓం నమ శివాయ ఓం నమ శివాయ ఓం నమ శివాయ అనుకుని ఏకాదశ ఏతత్ఫలం పరమేశ్వరార్పణమస్తు ఒక్కోదకం తెప్పిసి లేవండి